श्री महामृत्युंजय कवचम् श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युंजयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वरवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदम्। मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत् तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुप्रीताहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वती पतिः। देहारोग्यदलायुष्टे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे। सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनम्। नाभिमुर्वारुकमिव पातु मां पार्वती पतिः। वन्दनादुरयुग्मं मे पातु वामाङ्गशासनः। मृत्युर्जानुयुगं पातु दक्षयज्ञविनाशनः। जङ्घायुग्मं च मोक्षीय पातु मां चन्द्रशेखरः। मामृतासपदद्वन्द्वं पातु सर्वेश्वरो हरः। प्रसौ मे श्रीशिवः पातु नीलकण्ठस्य पार्श्वयोः। ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः। अधः पातु सदा शम्भुः सर्वपद्विनिवारणः। वारुण्यार्धनारीषु वायव्यां पातु शङ्करः। कपर्दे पातु कौवेर्या मेषान्यामीश्वरोऽवतु। ईशानः सलिले पायात् अघोरः पातु कानने। अन्तरिक्षे वामदेवः पायात् तत्पुरुषो भुवि। श्रीकण्ठः शयने पातु भोजने नीललोहितः। गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः। सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु। इति ते कथितं दिव्यं कवचं सर्वकामदम्। सर्वरक्षाकरं सर्वग्रहपीडानिवारणम्। दुःस्वप्ननाशनं पुण्यमायुरारोग्यदायकम्। त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य न विद्यते। लिखितं भूर्जपत्रे तु यैदं मे व्यदाहरेत्। तं दृष्टे पलायन्ते भूतप्रेतपिशाचका। डाकिन्यस्य चैव योगिन्यः सिद्धगन्धर्वराक्षसाः। बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात्। उपग्रहाश्चैव मारिभयं चोराभिचारिणः। इदं कवचमायुष्यं कथितं तव सुन्दरे। न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन। श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक
मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदम्। मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत् तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुप्रीताहृतान्। मृत्युञ्जयः समुद्दिष्टो देवता पार्वती पतिः। देहारोग्यदलायुष्वे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे। सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनम्। नाभिमुर्वारुकमिव पातु मां पार्वती पतिः। वन्दनादुरयुग्मं मे पातु वामाङ्गशासनः। मृत्युर्जानुयुगं पातु दक्षयज्ञविनाशनः। जङ्घायुग्मं च मोक्षीय पातु मां चन्द्रशेखरः। मामृतासपदद्वन्द्वं पातु सर्वेश्वरो हरः। प्रसौ मे श्रीशिवः पातु नीलकण्ठस्य पार्श्वयोः। ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः। अधः पातु सदा शम्भुः सर्वपद्विनिवारणः। वारुण्यार्धनारीषु वायव्यां पातु शङ्करः। कपर्दे पातु कौवेर्या मेषान्यामीश्वरोऽवतु। ईशानः सलिले पायात् अघोरः पातु कानने। अन्तरिक्षे वामदेवः पायात् तत्पुरुषो भुवि। श्रीकण्ठः शयने पातु भोजने नीललोहितः। गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः। सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु। इति ते कथितं दिव्यं कवचं सर्वकामदम्। सर्वरक्षाकरं सर्वग्रहपीडानिवारणम्। दुःस्वप्ननाशनं पुण्यमायुरारोग्यदायकम्। त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य न विद्यते। लिखितं भूर्जपत्रे तु यैदं मे व्यदाहरेत्। तं दृष्टे पलायन्ते भूतप्रेतपिशाचका। डाकिन्यस्य चैव योगिन्यः सिद्धगन्धर्वराक्षसाः। बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात्। उपग्रहाश्चैव मारिभयं चोराभिचारिणः। इदं कवचमायुष्यं कथितं तव सुन्दरे। न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन। श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक। मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदम्।
मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत् तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुभृताहृतान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वती पतिः देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनम् नाभिमुर्वारुकमिव पातु मां पार्वती पतिः वन्दनादुरयुग्मं मे पातु वामाङ्गशासनः मृत्युर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मोक्षीय पातु मां चन्द्रशेखरः मामृतासपदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसौ मे श्रीशिवः पातु नीलकण्ठस्य पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वपद्विनिवारणः वारुण्यार्धनारीषु वायव्यां पातु शङ्करः कपर्दे पातु कौवेर्या मेषान्यामीश्वरोऽवतु ईशानः सलिले पायात् अघोरः पातु कानने अन्तरिक्षे वामदेवः पायात् तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यमायुरारोग्यदायकम् त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य न विद्यते लिखितं भूर्जपत्रे तु यैदं मे व्यदाहरेत् तं दृष्टे पलायन्ते भूतप्रेतपिशाचका डाकिन्यस्य चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात् उपग्रहाश्चैव मारिभयं चोराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरे न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन।